CIET NCERT द्वारा प्रस्तुतम् अस्ति। षष्ठी कक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। पृष्ठसङ्ख्या 57-शतोत्तरशतं, पाठसङ्ख्या 15, पाठः वृक्षाः सत्पुरुषाः इव। अस्मिन् पृष्ठे बहूनि चित्राणि सन्ति। चित्रे बहवः बालकाः विद्यालयस्य उद्यानक्षेत्रे सन्ति। ते स्वशिक्षकेण सह वार्तालापं कुर्वन्ति। अत्र काचित् प्रदर्शिनी आयोजिता वर्तते। उद्याने पर्यावरणसम्बन्धिनः चित्राणि, पोस्टर् इत्यादि सन्ति। एकस्मिन् चित्रे बालकाः पर्यावरणविषये स्वशिक्षकं पृच्छन्ति। द्वितीये चित्रे शिक्षकः तान् वृक्षाणां महत्त्वविषये वदति। आगच्छन्तु तेषां वार्तालापं शृणुमः। पर्यावरणसंरक्षणस्य विषये एका प्रदर्शिनी विद्यालये आयोजिता अस्ति। छात्राः तां प्रदर्शनीं पश्यन्ति, शिक्षकेण सह संलापं च कुर्वन्ति। बालकाः वदन्ति, श्रीमन्, अहं जीवशास्त्रस्य पुस्तके पठामि यत् वृक्षाः शुद्धं वायुं यच्छन्ति। श्रीमन्, मम माता अपि वदति यत् वृक्षाः पूज्याः भवन्ति। शिक्षकः वदति, प्रियाः छात्राः, सत्यं, वृक्षाः शुद्धं वायुं, फलानि, पुष्पाणि च सर्वम् अपि यच्छन्ति, अतः ते पूज्याः। श्रीमन्, अहम् एकं सुभाषितं पठितवती यत् वृक्षाः सत्पुरुषाः सन्ति इति। किमेवम्? अस्तु, तर्हि तत् सुभाषितं श्रावयतु। अस्तु श्रीमन्। मुदिता सुभाषितं श्रावयति, अन्ये छात्राः अपि गायन्ति। पृष्ठसङ्ख्या 58-शतोत्तरशतम्। अत्र एकं चित्रं वर्तते। चित्रे द्वे बालिके स्तः। ते स्मितहासं कुर्वन्ति। एकः वृक्षः अस्ति। वृक्षे दोलाद्वयमस्ति। बालिके दोलायां दोलनं कुरुतः, प्रसन्नौ च स्तः। छायाम् अन्यस्य कुर्वन्ति, तिष्ठन्ति स्वयमातपे, फलान्यपि परार्थाय, वृक्षाः सत्पुरुषाः इव। पदच्छेदः। छायाम् अन्यस्य कुर्वन्ति, तिष्ठन्ति स्वयम् आतपे, फलानि अपि परार्थाय, वृक्षाः सत्पुरुषाः इव। अन्वयः। वृक्षाः स्वयम् आतपे तिष्ठन्ति, किन्तु अन्यस्य छायां कुर्वन्ति, फलानि अपि परार्थाय यच्छन्ति, अतः वृक्षाः सत्पुरुषाः इव सन्ति। भावार्थः। वृक्षाः स्वयं सूर्यस्य आतपे तिष्ठन्ति, किन्तु अन्येषां प्राणिनां कृते छायां कुर्वन्ति। फलानि अपि स्वयं न खादन्ति, अपितु अन्येभ्यः एव यच्छन्ति, अतः ते सत्पुरुषाः इव सन्ति। यतः ये सज्जनाः भवन्ति, ते स्वयं कष्टानि सहित्वा अपि अन्येषां हितं कुर्वन्ति। अत्र एकम् अपरं चित्रमपि अस्ति। अस्मिन् चित्रे एकः जनः स्वच्छताकार्यं करोति, वृक्षस्य अधःभागे तिष्ठति। द्वे बालके स्तः। बालकः वृक्षारोपणं करोति, बालिका च कूप्या साहाय्येन पादपे जलं यच्छति। 10 कूपसमावापी 10 वापी समो हृदः, 10 हृदसमः पुत्रः, 10 पुत्रसमो द्रुमः। पदच्छेदः। 10 कूपसमा वापी 10 वापी समः हृदः,
दशहृद समः पुत्रः दशपुत्र समः द्रुमः। अन्वयः दशकूपसमा वापी अस्ति। दशवापी समः हृदः अस्ति। दशहृद समः पुत्रः अस्ति। दशपुत्र समः द्रुमः अस्ति। भावार्थः दशकूपः समाना एका वापी भवति। एवमेव दशवापी समानः एकः हृदः भवति। दशहृदैः समानः एकः पुत्री अथवा पुत्रः भवति। तथैव दशसन्तानैः समानः एकः वृक्षः मूल्यवान् भवति। अर्थात् एकः वृक्षः सर्वाधिकः उपकारकः भवति। अतः सर्वे वृक्षारोपणं कुर्वन्तु। पृष्ठसङ्ख्या 49-100। अत्र एकं चित्रमस्ति। चित्रे एका लोमशिका अस्ति। सा तु वृक्षोपरि पादपानि धृत्वा पत्राणि खादाय ऊर्ध्वं मुखं करोति। वृक्षे वानरः तिष्ठति। एकः पक्षी अपि अस्ति। बहूनि फलानि तत्र विद्यन्ते। अहो येषां वरं जन्म सर्वप्राण्योपजीवनं सुजनस्यैव येषां वै विमुखा यान्ति नार्थिनः। पदच्छेदः अहो येषां वरं जन्म सर्वप्राणि उपजीवनं सुजनस्य इव येषां वै विमुखाः यान्ति न अर्थिनः। अन्वयः अहो येषां सर्वप्राण्योपजीवनं जन्म वरम् अस्ति सुजनस्य इव येषाम् अर्थिनः विमुखाः न यान्ति। भावार्थः श्रीकृष्णः युधिष्ठिरं वदति, हे युधिष्ठिर, अहो एतेषां वृक्षाणां जन्म श्रेष्ठमस्ति। यतः एतेषां जन्म सर्वेषां जीवानाम् उपकाराय भवति। यथा सज्जनेभ्यः जनानां निराशा न भवति, तथैव वृक्षाणां समीपे आगत्य अर्थिनां जनानां निराशा न भवति। तेषाम् आशानुरूपं वृक्षाः तेभ्यः फलानि पुष्पाणि छायां च यच्छन्ति। अपरं चित्रमपि अस्ति। अस्मिन् चित्रे एकः साधुः तपस्यां करोति। तपमग्नः अस्ति। वृक्षस्य अधोभागे तिष्ठति। वृक्षे बहूनि आम्रफलानि सन्ति। परोपकाराय फलन्ति वृक्षाः, परोपकाराय वहन्ति नद्यः, परोपकाराय दुहन्ति गावः, परोपकाराय इदं शरीरम्। पदच्छेदः परोपकाराय फलन्ति वृक्षाः, परोपकाराय वहन्ति नद्यः, परोपकाराय दुहन्ति गावः, परोपकाराय इदं शरीरम्। अन्वयः वृक्षाः परोपकाराय फलन्ति, नद्यः परोपकाराय वहन्ति, गावः परोपकाराय दुहन्ति, परोपकाराय एव इदं शरीरम् अस्ति। भावार्थः वृक्षस्य फलानि अन्ये खादन्ति, न तु वृक्षः स्वयं खादति। नदीनां जलस्य उपयोगमपि अन्ये एव प्राणिनः कुर्वन्ति। गावः अपि अन्येषां कृते एव दुग्धं यच्छन्ति। एवमेव अस्माकं जीवनमपि अन्येषाम् उपकाराय भवतु। पृष्ठसङ्ख्या 60-100। अत्र एकं चित्रमस्ति। चित्रे एकः जनः वृक्षविषये चिन्तयति। तस्य मस्तिष्के पुष्पाणि सन्ति, फलानि सन्ति, काष्ठम् अस्ति, मृत्तिका च अस्ति। पुष्पपत्रफलच्छाया मूलवल्कलदारुभिः धन्या महिरुहा येषां विमुखा यान्ति नार्थिनः। पदच्छेदः पुष्पपत्रफलछाया मूलवल्कलदारुभिः धन्याः महिरुहाः येषां विमुखः यान्ति न अर्थिनः। अन्वयः येषां
पुष्प पत्र फल छाया मूल वलकल दारुभिः अर्थिनः विमुखाः न यान्ति ते महीरुहाः धन्याः सन्ति। भावार्थः प्राणिनः वृक्षात् पुष्पाणि पत्राणि फलानि छायां मूलानि वल्कलानि काष्ठकानि च प्राप्नुवन्ति। अर्थात् वृक्षाणां पार्श्वे यत्किमपि अस्ति तत्सर्वमपि प्राणिनां कृते एव अस्ति। वृक्षाः कदापि याचकान् निराशान् न कुर्वन्ति, अतः वृक्षाः धन्याः सन्ति। अत्र एकम् अपरं चित्रम् अस्ति। चित्रे द्वौ मृगौ स्तः। मृगाणाम् उपरि मेघः वर्तते। मेघात् जलवृष्टिः अस्ति। पार्श्वभागे च नदी वहति। एकः मृगः जलं पिबति। पिबन्ति नद्यः स्वयमेव नाम्भः। स्वयं न खादन्ति फलानि वृक्षाः। नादन्ति सस्यं खलु वारिवाः। परोपकाराय सतां विभूतयः। पदच्छेदः। पिबन्ति नद्यः स्वयम् एव न अम्भः। स्वयं न खादन्ति फलानि वृक्षाः। न अदन्ति सस्यं खलु वारिवाः। परोपकाराय सतां विभूतयः। अन्वयः। नद्यः अम्भः स्वयम् एव न पिबन्ति। वृक्षाः अपि फलानि स्वयं न खादन्ति। वारिवाः अपि सस्यं न अदन्ति खलु, यतः सतां विभूतयः परोपकाराय भवन्ति। भावार्थः नद्यः स्वीयं जलं स्वयं न पिबन्ति, अपितु अन्येषाम् उपयोगाय यच्छन्ति। एवमेव वृक्षाः अपि फलानि स्वयं न खादन्ति। मेघाः अपि जलं वर्षन्ति, किन्तु वृष्ट्या उत्पन्नं सस्यं स्वयं न खादन्ति। अनेन प्रकारेण सज्जनानां सम्पदः अपि परोपकाराय भवन्ति। पृष्ठसङ्ख्या 61 वयं शब्दार्थान् जानीमः। तालिका शब्दः अर्थः हिंदी इंग्लिश मातृभाषया अर्थं लिखन्तु। आतपे सूर्यतापे धूप में इन द सनलाइट रिक्तस्थानं परार्थाय अन्येषां उपकाराय दूसरों के उपकार के लिए फॉर द सेक ऑफ अदर्स रिक्तस्थानं सत्पुरुषाः सज्जनाः सज्जन लोग नोबल मैन रिक्तस्थानं वापी दीर्घिका बावड़ी स्टेप वेल रिक्तस्थानं हृदः सरोवरः तालाब अथवा झील पॉन्ड अथवा लेक रिक्तस्थानं द्रुमः वृक्षः पेड़ ट्री रिक्तस्थानं वरं श्रेष्ठं श्रेष्ठ बेस्ट रिक्तस्थानं अर्थिनः प्राप्तुम इच्छुकाः प्राप्त करने के इच्छुक विशिंग टू रिसीव रिक्तस्थानं वहन्ति प्रवहन्ति बहती हैं फ्लॉज रिक्तस्थानं वल्कलं वृक्षस्य त्वक् पेड़ की छाल बाक ऑफ ट्री रिक्तस्थानं दारुभिः काष्ठैः लकड़ियों से बाय वुड रिक्तस्थानं महीरुहाः वृक्षाः पेड़ ट्रीज रिक्तस्थानं अम्भः जलम पानी वाटर रिक्तस्थानं वारिवाहाः मेघः बादल क्लाउड्स रिक्तस्थानं विभूतयः समृद्धयः समृद्धियाँ मैनिफेस्टेशंस रिक्तस्थानं सर्वाणि रिक्तस्थानानि आत्मना पूरणीयानि। वयम् अभ्यासं कुर्मः। प्रश्न संख्या 1 पाठे लिखितानि सुभाषितानि सस्वरं पठन्तु अवगच्छन्तु लिखन्तु स्मरन्तु च। प्रश्न संख्या 2 पाठस्य आधारेण अधोलिखितानां प्रश्नानाम् उत्तराणि एकपदेन लिखन्तु। क वृक्षाः स्वयं कुत्र तिष्ठन्ति? ख परोपकाराय काः वहन्ति?
ग दश वापि समः कः भवति। घ सत्पुरुषाः इव के सन्ति। ङ अर्थिनः केभ्यः विमुखाः न यान्ति। च वृक्षाः स्वयं कानि न खादन्ति। पृष्ठ संख्या 62 प्रश्न संख्या 3 पाठस्य आधारेण अधोलिखितानां प्रश्नानाम् उत्तराणि पूर्णवाक्येन लिखन्तु। क नद्यः किं न पिबन्ति। ख वृक्षाः अस्मभ्यं किं किं यच्छन्ति। ग इदं शरीरं किमर्थम् अस्ति। घ दशपुत्रसमः कः भवति। ङ केषां विभूतयः परोपकाराय भवन्ति। च अन्यस्य छायां के कुर्वन्ति। प्रश्न संख्या 4 पट्टिकातः उचितानि पदानि चित्वा रिक्तस्थानानि पूरयन्तु। पट्टिकायामस्ति तिष्ठन्ति सुजनस्येव विभूतयः वृक्षाः फलानि दशपुत्रः परोपकाराय यथा छायामन्यस्य कुर्वन्ति तिष्ठन्ति स्वयमातपे। क फलान्यपि परार्थाय रिक्तस्थानं सत्पुरुषा इव। ख दश हृदसमः पुत्रः रिक्तस्थानं समो द्रुमः। ग रिक्तस्थानं येषां वै विमुखा यान्ति नार्थिनः। घ रिक्तस्थानम् इदं शरीरम्। ङ स्वयं न खादन्ति रिक्तस्थानं वृक्षाः। च परोपकाराय सतां रिक्तस्थानं। रिक्तस्थानेषु एकं पदं पट्टिकातः चित्वा आत्मना पूरयन्तु। प्रश्न संख्या 5 उदाहरणानुसारम् अधोलिखितेषु वाक्येषु स्थूलाक्षरपदानां विभक्तिं निर्दिशन्तु। यथा वृक्षाः अन्यस्य कृते छायां कुर्वन्ति। छायां द्वितीया विभक्तिः। क वृक्षाः परार्थाय फलानि यच्छन्ति। फलानि रिक्तस्थानं। ख वृक्षाः सत्पुरुषाः इव सन्ति। सत्पुरुषाः रिक्तस्थानं। ग द्रुमः दश सन्तानसमः भवति। द्रुमः रिक्तस्थानं। घ वृक्षः प्राणिभ्यः काष्ठानि यच्छति। प्राणिभ्यः रिक्तस्थानं। ङ नद्यः जलं स्वयमेव न पिबन्ति। नद्यः रिक्तस्थानं। च सज्जनानां संगतिं करोतु। संगतिं रिक्तस्थानं। पृष्ठ संख्या 63 प्रश्न संख्या 6 अधोलिखितानां पदानां द्विवचने बहुवचने च रूपाणि लिखन्तु। यथा वृक्षः वृक्षौ वृक्षाः। इत्थमेव अग्रे पूरणीयमस्ति। क मेघः रिक्तस्थानं रिक्तस्थानं। ख हृदः रिक्तस्थानं रिक्तस्थानं। ग सत्पुरुषः रिक्तस्थानं रिक्तस्थानं। घ छाया रिक्तस्थानं रिक्तस्थानं। ङ वापि रिक्तस्थानं रिक्तस्थानं। च नदी रिक्तस्थानं रिक्तस्थानं। छ शरीरं रिक्तस्थानं रिक्तस्थानं। ज पुष्पं रिक्तस्थानं रिक्तस्थानं। रिक्तस्थानेषु उचितविभक्तिकं पदं लिखन्तु। प्रश्न संख्या 7 अधोलिखितानां पदानां परस्परं समुचितं मेलनं कृत्वा कः किं ददाति इति लिखन्तु। क वृक्षः दुग्धम्। उदाहरणं वृक्षः शुद्धं वायुं ददाति। ख गौः प्रकाशं रिक्तस्थानं। ग सूर्यः विद्यां रिक्तस्थानं। घ नदी शुद्धं वायुं रिक्तस्थानं। ङ अग्निः जलं रिक्तस्थानं। च शिक्षकः तापं रिक्तस्थानम्। अत्र पदानि मिश्रितकृत्वा दत्तानि सन्ति। एकस्य एकेन सह मेलनं कृत्वा शुद्धं वाक्यं लिखन्तु। प्रश्न संख्या 8 अधोलिखितानां क्रियापदानां लट् लकारे प्रथमपुरुषस्य रूपाणि लिखन्तु। यथा कुर्वन्ति
करोति कुरुतः कुर्वन्ति। तिष्ठन्ति रिक्तस्थानं रिक्तस्थानं रिक्तस्थानं। फलन्ति रिक्तस्थानं रिक्तस्थानं रिक्तस्थानं। यान्ति रिक्तस्थानं रिक्तस्थानं रिक्तस्थानं। पिबन्ति रिक्तस्थानं रिक्तस्थानं रिक्तस्थानं। खादन्ति रिक्तस्थानं रिक्तस्थानं रिक्तस्थानं। रिक्तस्थानानि आत्मना पूरणीयानि सन्ति। पृष्ठ संख्या 64 योग्यता विस्तरः। प्रश्न संख्या 1 अधोलिखितां प्रहेलिकां पठित्वा उत्तरं वदन्तु। वृक्षाग्रवासी न च पक्षिराजः, त्रिनेत्रधारी न च शूलपाणिः, त्वग्वस्त्रधारी न च सिद्धयोगी, जलं च बिभ्रन् घटो न मेघः। अत्र सहायतां कर्तुं चित्रम् अस्ति। नारिकेलवृक्षाणि अत्र चित्रितानि सन्ति। परियोजना कार्यं। प्रश्न संख्या 1 विद्यालयं गृहं वा परितः विद्यमानानां पञ्चपादपानाम् उत वृक्षाणां संरक्षणं कुर्वन्तु। प्रश्न संख्या 2 अन्तर्जालस्य साहाय्येन परोपकारविषये 10 सुभाषितानां संग्रहणं कुर्वन्तु। रिपीट इति 15 पाठः समाप्तः। शृण्वन्तः आसन् षष्ठीकक्षायाः संस्कृतस्य ध्वनिपाठ्यपुस्तकं दीपकम्। वाचनस्वरः डॉक्टर चंचल कुमारी, ध्वन्याङ्कनं मंजू कुमारी, निर्माणसहयोगः कुसुमलता, निर्देशनम् एवं निर्माणं विमलेश चौधरी एवञ्च प्रस्तुतिः CIET NCERT नवदेहली भारतम्।